श्रीगणेशाय नमः। अथ श्री त्रैलोक्यमोहन गणपति कवचम्। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने। कार्यारम्भेषु सर्वेषु पूज्यते यः सुरैरपि विनियोगः। श्रीमन्महागणपतेः कवचस्य ऋषिः शिवः, गणपतिर्देवता च, गायत्री छन्दः एव च। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। शक्तिः स्वाहा ग्लौं बीजं विनियोगस्य कीर्तितः। अथ न्यासः। ॐ श्रीं ह्रीं क्लीं अङ्गुष्ठाभ्यां नमः। ग्लौं गं गणपतये तर्जनीभ्यां नमः। वरवरद मध्यमाभ्यां नमः। सर्वजनं मे अनामिकाभ्यां नमः। वशमानय कनिष्ठिकाभ्यां नमः। स्वाहा करतलकरपृष्ठाभ्यां नमः। ध्यानम्। हस्तीन्द्राननमिन्दुचूडमरुणच्छायं त्रिनेत्रं रसात् आश्लिष्टं प्रियया सपद्मकरया श्वाङ्कस्थया सन्ततं। बीजापूरगदाधनुस्त्रिशिखयुक् चक्राब्जपाशोत्पला व्रीह्यग्रस्वविषाणरत्नकलशान् हस्तैर्वहन्तं भजे। अथ कवचम्। ॐ ब्रह्मबीजं शिरः पातु केवलं मुक्तिदायकम्। श्रीं बीजमक्षिणी पातु सर्वसिद्धिसमर्पकम्। हृल्लेखाश्रोत्रयोः पातु सर्वशत्रुविनाशिनी। कामबीजं कपोलौ च सर्वदुष्टनिवारणम्। ग्लौं गं च गणपतये वाचं पातु विनायकः। वरबीजं तथा जिह्वां वरदं हस्तयोस्तथा। सर्वजनं मे च बाहु द्वयं कण्ठं गणेश्वरः। वशं मे पातु हृदयं पातु सिद्धीश्वरस्तथा। नाभिमानय मे पातु सर्वसिद्धिविनायकः। जङ्घयोर्गुल्फयोः स्वाहा सर्वाङ्गं विघ्ननायकः। गणपतिस्त्वग्रतः पातु गणेशः पृष्ठतस्तथा। दक्षिणे सिद्धिदः पातु वामे विश्वार्तिहारकः। दुर्जयो रक्षतु प्राच्याम् आग्नेयां गणपतस्तथा। दक्षिणस्यां गिरिजजौ नैरृत्यां शम्भुनन्दनः। प्रतीच्यां स्थाणुजः पातु वायव्याम् आखुवाहनः। कौबीर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः। अधो गणपतिः पातु ऊर्ध्वं पातु विनायकः। एताभ्यो 10 दिग्भ्यस्तु पातु नित्यं गणेश्वरः। इदं कवचमाहात्म्यं न देयं यस्य कस्यचित्। यस्य स्मरणमात्रेण मृत्योर्मृत्यु भवेत् स्वयम्। इतीदं कथितं देवी ब्रह्मविद्याकलेवरम्। त्रैलोक्यमोहनं नाम कवचं ब्रह्मरूपकम्। सप्तकोटिमहामन्त्रास्तत्रादौ कथिताः प्रिये। महागणपतेर्दिव्यं कवचं मन्मुखोदितं। गुरुमभ्यर्च्य विधिवत्
कवचं यः पठेद्यतः त्रिः सकृद्वा यथा न्यासं सोऽपि पुण्ययुतो नरः देशिकः सर्वमन्त्रेषु ह्यधिकारी जपादिषु देवमभ्यर्च्य विधिवत् पुरश्चर्यां समाचरेत् अष्टोत्तरशतं जप्त्वा दशांशं हवनादिकां ततस्तु सिद्धकवचः पूर्णतामदनोपमः मन्त्रसिद्धिर्भवेत् तस्य पुरश्चर्या विधानतः गद्यपद्यमयी वाणी तस्य वक्त्रात् प्रजापते वक्त्रे तस्य वसेद्वाणी कमला निश्चला गृहे पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सकृत् अपि वर्षसहस्रायाः पूजायाः फलमाप्नुयात् विलिख्य भूर्जपत्रे तु स्वर्णस्थधारयेद्यदि कण्ठे वा दक्षिणे बाहौ सकुर्याद्दासवज्जगत् त्रैलोक्यं क्षोभवत्येव त्रैलोक्यविजयी भवेत् तद्गात्रं प्राप्य शस्त्राणि ब्रह्मास्त्रादीनि याति च मान्यानि कुसुमानीव सुखदानि भवन्ति हि स्पर्धान्निर्धूय भवने लक्ष्मीर्वाणी मुखे वसेत् इदं कवचमज्ञात्वा यो जपेत् गणनायकं न स सिद्धिमवाप्नोति मूढो वर्षशतैरपि सर्वशत्रुक्षयकरं सर्वविघ्ननिवारणं सर्वापत्येकशमनं सर्वमोक्षस्य हेतुकं श्रीगणपतिदेवार्पणमस्तु ब्रह्मबीजं शिरः पातु केवलं मुक्तिदायकं श्रीं बीजमक्षिणी पातु सर्वसिद्धिसमर्पकं हृल्लेखाश्रोत्रयोः पातु सर्वशत्रुविनाशिनी कामबीजं कपोलौ च सर्वदुष्टनिवारणं ग्लौं गं च गणपतये वाचं पातु विनायकः वरबीजं तथा जिह्वां वरदं हस्तयोस्तथा सर्वजनं मे च बाहु द्वयं कण्ठं गणेश्वरः वशं मे पातु हृदयं पातु सिद्धीश्वरस्तथा नाभिमानय मे पातु सर्वसिद्धिविनायकः जङ्घयोर्गुल्फयोः स्वाहा सर्वाङ्गं विघ्ननायकः गणपतिस्त्वग्रतः पातु गणेशः पृष्ठतस्तथा दक्षिणे सिद्धिदः पातु वामे विश्वार्तिहारकः दुर्जयो रक्षतु प्राच्याम् आग्नेयां गणपतस्तथा दक्षिणस्यां गिरिजजौ नैरृत्यां शम्भुनन्दनः प्रतीच्यां स्थाणुजः पातु वायव्याम् आखुवाहनः कौबीर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः अधो गणपतिः पातु ऊर्ध्वं पातु विनायकः एताभ्यो दश दिग्भ्यस्तु पातु नित्यं गणेश्वरः इदं कवचमाहात्म्यं न देयं यस्य कस्यचित् यस्य स्मरणमात्रेण मृत्योर्मृत्यु भवेत् स्वयम् इतीदं कथितं देवी ब्रह्मविद्याकलेवरं
त्रैलोक्यमोहनं नाम कवचं ब्रह्मरूपकम् सप्तकोटिमहामन्त्रास्तत्रादौ कथिताः प्रिये महागणपतेर्दिव्यं कवचं मन्मुखोदितं गुरुमभ्यर्च्य विधिवत् कवचं यः पठेद्यतः त्रिः सकृद्वा यथा न्यासं सोऽपि पुण्ययुतो नरः देशिकः सर्वमन्त्रेषु ह्यधिकारी जपादिषु देवमभ्यर्च्य विधिवत् पुरश्चर्यां समाचरेत् अष्टोत्तरशतं जप्त्वा दशांशं हवनादिकां ततस्तु सिद्धकवचः पूर्णतामदनोपमः मन्त्रसिद्धिर्भवेत् तस्य पुरश्चर्या विधानतः गद्यपद्यमयी वाणी तस्य वक्त्रात् प्रजापते वक्त्रे तस्य वसेद्वाणी कमला निश्चला गृहे पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सकृत् अपि वर्षसहस्रायाः पूजायाः फलमाप्नुयात् विलिख्य भूर्जपत्रे तु स्वर्णस्थधारयेद्यदि कण्ठे वा दक्षिणे बाहौ सकुर्याद्दासवज्जगत् त्रैलोक्यं क्षोभवत्येव त्रैलोक्यविजयी भवेत् तद्गात्रं प्राप्य शस्त्राणि ब्रह्मास्त्रादीनि याति च मान्यानि कुसुमानीव सुखदानि भवन्ति हि स्पर्धान्निर्धूय भवने लक्ष्मीर्वाणी मुखे वसेत् इदं कवचमज्ञात्वा यो जपेत् गणनायकं न स सिद्धिमवाप्नोति मूढो वर्षशतैरपि सर्वशत्रुक्षयकरं सर्वविघ्ननिवारणं सर्वापत्येकशमनं सर्वमोक्षस्य हेतुकं श्रीगणपति देवार्पणमस्तु। ब्रह्मबीजं शिरः पातु केवलं मुक्तिदायकं श्रीं बीजमक्षिणी पातु सर्वसिद्धिसमर्पकं हृल्लेखाश्रोत्रयोः पातु सर्वशत्रुविनाशिनी कामबीजं कपोलौ च सर्वदुष्टनिवारणं ग्लौं गं च गणपतये वाचं पातु विनायकः वरबीजं तथा जिह्वां वरदं हस्तयोस्तथा सर्वजनं मे च बाहु द्वयं कण्ठं गणेश्वरः वशं मे पातु हृदयं पातु सिद्धीश्वरस्तथा नाभिमानय मे पातु सर्वसिद्धिविनायकः जङ्घयोर्गुल्फयोः स्वाहा सर्वाङ्गं विघ्ननायकः गणपतिस्त्वग्रतः पातु गणेशः पृष्ठतस्तथा दक्षिणे सिद्धिदः पातु वामे विश्वार्तिहारकः दुर्जयो रक्षतु प्राच्याम् आग्नेयां गणपतस्तथा दक्षिणस्यां गिरिजजौ नैररित्यां शम्भुनन्दनः प्रतीच्यां स्थाणुजः पातु वायव्याम् आखुवाहनः कौबीर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः अधो गणपतिः पातु ऊर्ध्वं पातु विनायकः एताभ्यो 10 दिग्भ्यस्तु
पातु नित्यं गणेश्वरः। इदं कवचमाहात्म्यं न देयं यस्य कस्यचित् यस्य स्मरणमात्रेण मृत्योर्मृत्यु भवेत् स्वयम् इतीदं कथितं देवी ब्रह्मविद्याकलेवरम्। त्रैलोक्यमोहनं नाम कवचं ब्रह्मरूपकम्। सप्तकोटिमहामन्त्रास्तत्रादौ कथिताः प्रिये। महागणपतेर्दिव्यं कवचं मन्मुखोदितं गुरुमभ्यर्च्य विधिवत् कवचं यः पठेद् यतः त्रिः सकृद्वा यथा न्यासं सोऽपि पुण्ययुतो नरः। देशिकः सर्वमन्त्रेषु ह्यधिकारी जपादिषु देवमभ्यर्च्य विधिवत् पुरश्चर्यां समाचरेत्। अष्टोत्तरशतं जप्त्वा दशांशं हवनादिकां ततस्तु सिद्धकवचः पूर्णतामदनोपमः। मन्त्रसिद्धिर्भवेत् तस्य पुरश्चर्या विधानतः। गद्यपद्यमयी वाणी तस्य वक्त्रात् प्रजापते वक्त्रे तस्य वसेद्वाणी कमला निश्चला गृहे। पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सकृत् अपि वर्षसहस्रायाः पूजायाः फलमाप्नुयात्। विलिख्य भूर्जपत्रे तु स्वर्णस्थधारयेद् यदि कण्ठे वा दक्षिणे बाहौ सकुर्याद्दासवज्जगत्। त्रैलोक्यं क्षोभवत्येव त्रैलोक्यविजयी भवेत्। तद्गात्रं प्राप्य शस्त्राणि ब्रह्मास्त्रादीनि याति च मान्यानि कुसुमानीव सुखदानि भवन्ति हि। स्पर्धान्निर्धूय भवने लक्ष्मीर्वाणी मुखे वसेत्। इदं कवचमज्ञात्वा यो जपेत् गणनायकं न स सिद्धिमवाप्नोति मूढो वर्षशतैरपि। सर्वशत्रुक्षयकरं सर्वविघ्ननिवारणं सर्वापत्येकशमनं सर्वमोक्षस्य हेतुकं श्रीगणपति देवार्पणमस्तु। ब्रह्मबीजं शिरः पातु केवलं मुक्तिदायकं। श्रीं बीजमक्षिणी पातु सर्वसिद्धिसमर्पकम्। हृल्लेखाश्रोत्रयोः पातु सर्वशत्रुविनाशिनी। कामबीजं कपोलौ च सर्वदुष्टनिवारणं। ग्लौं गं च गणपतये वाचं पातु विनायकः। वरबीजं तथा जिह्वां वरदं हस्तयोस्तथा। सर्वजनं मे च बाहु द्वयं कण्ठं गणेश्वरः। वशं मे पातु हृदयं पातु सिद्धीश्वरस्तथा। नाभिमानय मे पातु सर्वसिद्धिविनायकः। जङ्घयोर्गुल्फयोः स्वाहा सर्वाङ्गं विघ्ननायकः। गणपतिस्त्वग्रतः पातु गणेशः पृष्ठतस्तथा। दक्षिणे सिद्धिदः पातु वामे विश्वार्तिहारकः। दुर्जयो रक्षतु प्राच्याम् आग्नेयां गणपतस्तथा। दक्षिणस्यां गिरिजजौ नैररित्यां शम्भुनन्दनः। प्रतीच्यां स्थाणुजः पातु
वायव्याम् आखुवाहनः कौबेर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः अधो गणपतिः पातु ऊर्ध्वं पातु विनायकः एताभ्यो 10 दिग्भ्यस्तु पातु नित्यं गणेश्वरः इदं कवचमाहात्म्यं न देयं यस्य कस्यचित् यस्य स्मरणमात्रेण मृत्योर्मृत्यु भवेत् स्वयम् इतीदं कथितं देवी ब्रह्मविद्याकलेवरम् त्रैलोक्यमोहनं नाम कवचं ब्रह्मरूपकम् 7 कोटिमहामन्त्रास्तत्रादौ कथिताः प्रिये महागणपतेर्दिव्यं कवचं मन्मुखोदितं गुरुमभ्यर्च्य विधिवत् कवचं यः पठेद्यतः 3 सकृद्वा यथा न्यासं सोऽपि पुण्ययुतो नरः देशिकः सर्वमन्त्रेषु ह्यधिकारी जपादिषु देवमभ्यर्च्य विधिवत् पुरश्चर्यां समाचरेत् 800 जप्त्वा दशांशं हवनादिकां ततस्तु सिद्धकवचः पूर्णतामदनोपमः मन्त्रसिद्धिर्भवेत् तस्य पुरश्चर्या विधानतः गद्यपद्यमयी वाणी तस्य वक्त्रात् प्रजापते वक्त्रे तस्य वसेद्वाणी कमला निश्चला गृहे पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सकृत् अपि वर्षसहस्रायाः पूजायाः फलमाप्नुयात् विलिख्य भूर्जपत्रे तु स्वर्णस्थधारयेद्यदि कण्ठे वा दक्षिणे बाहौ सकुर्याद्दासवज्जगत् त्रैलोक्यं क्षोभवत्येव त्रैलोक्यविजयी भवेत् तद्गात्रं प्राप्य शस्त्राणि ब्रह्मास्त्रादीनि याति च मान्यानि कुसुमानीव सुखदानि भवन्ति हि स्पर्धान्निर्धूय भवने लक्ष्मीर्वाणी मुखे वसेत् इदं कवचमज्ञात्वा यो जपेत् गणनायकं न स सिद्धिमवाप्नोति मूढो वर्षशतैरपि सर्वशत्रुक्षयकरं सर्वविघ्ननिवारणं सर्वापत्येकशमनं सर्वमोक्षस्य हेतुकं श्रीगणपति देवार्पणमस्तु ब्रह्मबीजं शिरः पातु केवलं मुक्तिदायकं श्रीं बीजमक्षिणी पातु सर्वसिद्धिसमर्पकं हृल्लेखाश्रोत्रयोः पातु सर्वशत्रुविनाशिनी कामबीजं कपोलौ च सर्वदुष्टनिवारणं ग्लौं गं च गणपतये वाचं पातु विनायकः वरबीजं तथा जिह्वां वरदं हस्तयोस्तथा सर्वजनं मे च बाहु द्वयं कण्ठं गणेश्वरः वशं मे पातु हृदयं पातु सिद्धीश्वरस्तथा नाभिमानय मे पातु सर्वसिद्धिविनायकः जङ्घयोर्गुल्फयोः स्वाहा सर्वाङ्गं विघ्ननायकः गणपतिस्त्वग्रतः पातु गणेशः पृष्ठतस्तथा दक्षिणे सिद्धिदः पातु
वामे विश्वार्तिहारकः दुर्जयो रक्षतु प्राच्याम् आग्नेयां गणपतस्तथा दक्षिणस्यां गिरिजजौ नैररित्यां शम्भुनन्दनः प्रतीच्यां स्थाणुजः पातु वायव्याम् आखुवाहनः कौबेर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः अधो गणपतिः पातु ऊर्ध्वं पातु विनायकः एताभ्यो 10 दिग्भ्यस्तु पातु नित्यं गणेश्वरः इदं कवचमाहात्म्यं न देयं यस्य कस्यचित् यस्य स्मरणमात्रेण मृत्योर्मृत्यु भवेत् स्वयम् इतीदं कथितं देवी ब्रह्मविद्याकलेवरम् त्रैलोक्यमोहनं नाम कवचं ब्रह्मरूपकम् 7 कोटिमहामन्त्रास्तत्रादौ कथिताः प्रिये महागणपतेर्दिव्यं कवचं मन्मुखोदितं गुरुमभ्यर्च्य विधिवत् कवचं यः पठेद्यतः 3 सकृद्वा यथा न्यासं सोऽपि पुण्ययुतो नरः देशिकः सर्वमन्त्रेषु ह्यधिकारी जपादिषु देवमभ्यर्च्य विधिवत् पुरश्चर्यां समाचरेत् अष्टोत्तरशतं जप्त्वा दशांशं हवनादिकां ततस्तु सिद्धकवचः पूर्णतामदनोपमः मन्त्रसिद्धिर्भवेत् तस्य पुरश्चर्याविधानतः गद्यपद्यमयी वाणी तस्य वक्त्रात् प्रजापते वक्त्रे तस्य वसेद्वाणी कमला निश्चला गृहे पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सकृत् अपि वर्षसहस्रायाः पूजायाः फलमाप्नुयात् विलिख्य भूर्जपत्रे तु स्वर्णस्थधारयेद्यदि कण्ठे वा दक्षिणे बाहौ सकुर्याद्दासवज्जगत् त्रैलोक्यं क्षोभवत्येव त्रैलोक्यविजयी भवेत् तद्गात्रं प्राप्य शस्त्राणि ब्रह्मास्त्रादीनि याति च मान्यानि कुसुमानीव सुखदानि भवन्ति हि स्पर्धान्निर्धूय भवने लक्ष्मीर्वाणी मुखे वसेत् इदं कवचमज्ञात्वा यो जपेत् गणनायकं न स सिद्धिमवाप्नोति मूढो वर्षशतैरपि सर्वशत्रुक्षयकरं सर्वविघ्ननिवारणं सर्वापत्येकशमनं सर्वमोक्षस्य हेतुकं श्रीगणपति देवार्पणमस्तु ब्रह्मबीजं शिरः पातु केवलं मुक्तिदायकं श्रीं बीजमक्षिणी पातु सर्वसिद्धिसमर्पकं हृल्लेखाश्रोत्रयोः पातु सर्वशत्रुविनाशिनी कामबीजं कपोलौ च सर्वदुष्टनिवारणं ग्लौं गं च गणपतये वाचं पातु विनायकः वरबीजं तथा जिह्वां वरदं हस्तयोस्तथा सर्वजनं मे च बाहु द्वयं कण्ठं गणेश्वरः वशं मे पातु हृदयं पातु सिद्धीश्वरस्तथा नाभिमानय मे पातु
सर्वसिद्धिविनायकः जङ्घयोर्गुल्फयोः स्वाहा सर्वाङ्गं विघ्ननायकः गणपतिस्त्वग्रतः पातु गणेशः पृष्ठतस्तथा दक्षिणे सिद्धिदः पातु वामे विश्वार्तिहारकः दुर्जयो रक्षतु प्राच्याम् आग्नेयां गणपतस्तथा दक्षिणस्यां गिरिजजौ नैररित्यां शम्भुनन्दनः प्रतीच्यां स्थाणुजः पातु वायव्याम् आखुवाहनः कौबीर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः अधो गणपतिः पातु ऊर्ध्वं पातु विनायकः एताभ्यो 10 दिग्भ्यस्तु पातु नित्यं गणेश्वरः इदं कवचमाहात्म्यं न देयं यस्य कस्यचित् यस्य स्मरणमात्रेण मृत्योर्मृत्यु भवेत् स्वयम् इतीदं कथितं देवी ब्रह्मविद्याकलेवरम् त्रैलोक्यमोहनं नाम कवचं ब्रह्मरूपकम् सप्तकोटिमहामन्त्रास्तत्रादौ कथिताः प्रिये महागणपतेर्दिव्यं कवचं मन्मुखोदितं गुरुमभ्यर्च्य विधिवत् कवचं यः पठेद्यतः त्रिः सकृद्वा यथा न्यासं सोऽपि पुण्ययुतो नरः देशिकः सर्वमन्त्रेषु ह्यधिकारी जपादिषु देवमभ्यर्च्य विधिवत् पुरश्चर्यां समाचरेत् अष्टोत्तरशतं जप्त्वा दशांशं हवनादिकाम् ततस्तु सिद्धकवचः पूर्णतामदनोपमः मन्त्रसिद्धिर्भवेत् तस्य पुरश्चर्या विधानतः गद्यपद्यमयी वाणी तस्य वक्त्रात् प्रजापते वक्त्रे तस्य वसेद्वाणी कमला निश्चला गृहे पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सकृत् अपि वर्षसहस्रायाः पूजायाः फलमाप्नुयात् विलिख्य भूर्जपत्रे तु स्वर्णस्थधारयेद्यदि कण्ठे वा दक्षिणे बाहौ सकुर्याद्दासवज्जगत् त्रैलोक्यं क्षोभवत्येव त्रैलोक्यविजयी भवेत् तद्गात्रं प्राप्य शस्त्राणि ब्रह्मास्त्रादीनि याति च मान्यानि कुसुमानीव सुखदानि भवन्ति हि स्पर्धान्निर्धूय भवने लक्ष्मीर्वाणी मुखे वसेत् इदं कवचमज्ञात्वा यो जपेत् गणनायकं न स सिद्धिमवाप्नोति मूढो वर्षशतैरपि सर्वशत्रुक्षयकरं सर्वविघ्ननिवारणं सर्वापत्येकशमनं सर्वमोक्षस्य हेतुकम् श्रीगणपति देवार्पणमस्तु ब्रह्मबीजं शिरः पातु केवलं मुक्तिदायकं श्रीं बीजमक्षिणी पातु सर्वसिद्धिसमर्पकं हृल्लेखाश्रोत्रयोः पातु सर्वशत्रुविनाशिनी कामबीजं कपोलौ च सर्वदुष्टनिवारणं ग्लौं गं च गणपतये वाचं पातु विनायकः वरबीजं तथा जिह्वां
वरदं हस्तयोस्तथा सर्वजनं मे च बाहु द्वयं कण्ठं गणेश्वरः वशं मे पातु हृदयं पातु सिद्धीश्वरस्तथा नाभिमानय मे पातु सर्वसिद्धिविनायकः जङ्घयोर्गुल्फयोः स्वाहा सर्वाङ्गं विघ्ननायकः गणपतिस्त्वग्रतः पातु गणेशः पृष्ठतस्तथा दक्षिणे सिद्धिदः पातु वामे विश्वार्तिहारकः दुर्जयो रक्षतु प्राच्याम् आग्नेयां गणपतस्तथा दक्षिणस्यां गिरिजजौ नैररित्यां शम्भुनन्दनः प्रतीच्यां स्थाणुजः पातु वायव्याम् आखुवाहनः कौबीर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः अधो गणपतिः पातु ऊर्ध्वं पातु विनायकः एताभ्यो 10 दिग्भ्यस्तु पातु नित्यं गणेश्वरः इदं कवचमाहात्म्यं न देयं यस्य कस्यचित् यस्य स्मरणमात्रेण मृत्योर्मृत्युर्भवेत् स्वयम् इतीदं कथितं देवी ब्रह्मविद्याकलेवरं त्रैलोक्यमोहनं नाम कवचं ब्रह्मरूपकं सप्तकोटिमहामन्त्रास्तत्रादौ कथिताः प्रिये महागणपतेर्दिव्यं कवचं मन्मुखोदितं गुरुमभ्यर्च्य विधिवत् कवचं यः पठेद्यतः 3 सकृद्वा यथा न्यासं सोऽपि पुण्ययुतो नरः देशिकः सर्वमन्त्रेषु ह्यधिकारी जपादिषु देवमभ्यर्च्य विधिवत् पुरश्चर्यां समाचरेत् अष्टोत्तरशतं जप्त्वा दशांशं हवनादिकां ततस्तु सिद्धकवचः पूर्णतामदनोपमः मन्त्रसिद्धिर्भवेत् तस्य पुरश्चर्याविधानतः गद्यपद्यमयी वाणी तस्य वक्त्रात् प्रजापते वक्त्रे तस्य वसेद्वाणी कमला निश्चला गृहे पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सकृत् अपि वर्षसहस्रायाः पूजायाः फलमाप्नुयात् विलिख्य भूर्जपत्रे तु स्वर्णस्थधारयेद्यदि कण्ठे वा दक्षिणे बाहौ सकुर्याद्दासवज्जगत् त्रैलोक्यं क्षोभवत्येव त्रैलोक्यविजयी भवेत् तद्गात्रं प्राप्य शस्त्राणि ब्रह्मास्त्रादीनि याति च मान्यानि कुसुमानीव सुखदानि भवन्ति हि स्पर्धान्निर्धूय भवने लक्ष्मीर्वाणी मुखे वसेत् इदं कवचमज्ञात्वा यो जपेत् गणनायकं न स सिद्धिमवाप्नोति मूढो वर्षशतैरपि सर्वशत्रुक्षयकरं सर्वविघ्ननिवारणं सर्वापत्येकशमनं सर्वमोक्षस्य हेतुकं श्रीगणपति देवार्पणमस्तु ब्रह्मबीजं शिरः पातु केवलं मुक्तिदायकं श्रीं बीजमक्षिणी पातु सर्वसिद्धिसमर्पकं हृल्लेखाश्रोत्रयोः पातु
सर्वशत्रुविनाशिनी कामबीजं कपोलौ च सर्वदुष्टनिवारणं ग्लौं गं च गणपतये वाचं पातु विनायकः वरबीजं तथा जिह्वां वरदं हस्तयोस्तथा सर्वजनं मे च बाहु द्वयं कण्ठं गणेश्वरः वशं मे पातु हृदयं पातु सिद्धीश्वरस्तथा नाभिमानय मे पातु सर्वसिद्धिविनायकः जङ्घयोर्गुल्फयोः स्वाहा सर्वाङ्गं विघ्ननायकः गणपतिस्त्वग्रतः पातु गणेशः पृष्ठतस्तथा दक्षिणे सिद्धिदः पातु वामे विश्वार्तिहारकः दुर्जयो रक्षतु प्राच्याम् आग्नेयां गणपतस्तथा दक्षिणस्यां गिरिजजौ नैरृत्यां शम्भुनन्दनः प्रतीच्यां स्थाणुजः पातु वायव्याम् आखुवाहनः कौबीर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः अधो गणपतिः पातु ऊर्ध्वं पातु विनायकः एताभ्यो 10 दिग्भ्यस्तु पातु नित्यं गणेश्वरः इदं कवचमाहात्म्यं न देयं यस्य कस्यचित् यस्य स्मरणमात्रेण मृत्योर्मृत्यु भवेत् स्वयम् इतीदं कथितं देवी ब्रह्मविद्याकलेवरं त्रैलोक्यमोहनं नाम कवचं ब्रह्मरूपकं सप्तकोटिमहामन्त्रास्तत्रादौ कथिताः प्रिये महागणपतेर्दिव्यं कवचं मन्मुखोदितं गुरुमभ्यर्च्य विधिवत् कवचं यः पठेद्यतः 3 सकृद्वा यथा न्यासं सोऽपि पुण्ययुतो नरः देशिकः सर्वमन्त्रेषु ह्यधिकारी जपादिषु देवमभ्यर्च्य विधिवत् पुरश्चर्यां समाचरेत् अष्टोत्तरशतं जप्त्वा दशांशं हवनादिकां ततस्तु सिद्धकवचः पूर्णतामदनोपमः मन्त्रसिद्धिर्भवेत् तस्य पुरश्चर्या विधानतः गद्यपद्यमयी वाणी तस्य वक्त्रात् प्रजापते वक्त्रे तस्य वसेद्वाणी कमला निश्चला गृहे पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सकृत् अपि वर्षसहस्रायाः पूजायाः फलमाप्नुयात् विलिख्य भूर्जपत्रे तु स्वर्णस्थधारयेद्यदि कण्ठे वा दक्षिणे बाहौ सकुर्याद्दासवज्जगत् त्रैलोक्यं क्षोभवत्येव त्रैलोक्यविजयी भवेत् तद्गात्रं प्राप्य शस्त्राणि ब्रह्मास्त्रादीनि याति च मान्यानि कुसुमानीव सुखदानि भवन्ति हि स्पर्धान्निर्धूय भवने लक्ष्मीर्वाणी मुखे वसेत् इदं कवचमज्ञात्वा यो जपेत् गणनायकं न स सिद्धिमवाप्नोति मूढो वर्षशतैरपि सर्वशत्रुक्षयकरं सर्वविघ्ननिवारणं सर्वापत्येकशमनं
सर्वमोक्षस्य हेतुकम् श्रीगणपति देवार्पणमस्तु। ब्रह्मबीजं शिरः पातु केवलं मुक्तिदायकम् श्रीं बीजमक्षिणी पातु सर्वसिद्धिसमर्पकम् हृल्लेखा श्रोत्रयोः पातु सर्वशत्रुविनाशिनी कामबीजं कपोलौ च सर्वदुष्टनिवारणम् ग्लौं गं च गणपतये वाचं पातु विनायकः वरबीजं तथा जिह्वां वरदं हस्तयोस्तथा सर्वजनं मे च बाहु द्वयं कण्ठं गणेश्वरः वशं मे पातु हृदयं पातु सिद्धीश्वरस्तथा नाभिमानय मे पातु सर्वसिद्धिविनायकः जङ्घयोर्गुल्फयोः स्वाहा सर्वाङ्गं विघ्ननायकः गणपतिस्त्वग्रतः पातु गणेशः पृष्ठतस्तथा दक्षिणे सिद्धिदः पातु वामे विश्वार्तिहारकः दुर्जयो रक्षतु प्राच्याम् आग्नेयां गणपतस्तथा दक्षिणस्यां गिरिजजौ नैररित्यां शम्भुनन्दनः प्रतीच्यां स्थाणुजः पातु वायव्याम् आखुवाहनः कौबीर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः अधो गणपतिः पातु ऊर्ध्वं पातु विनायकः एताभ्यो 10 दिग्भ्यस्तु पातु नित्यं गणेश्वरः इदं कवचमाहात्म्यं न देयं यस्य कस्यचित् यस्य स्मरणमात्रेण मृत्योर्मृत्यु भवेत् स्वयम् इतीदं कथितं देवी ब्रह्मविद्याकलेवरम् त्रैलोक्यमोहनं नाम कवचं ब्रह्मरूपकम् सप्तकोटिमहामन्त्रास्तत्रादौ कथिताः प्रिये महागणपतेर्दिव्यं कवचं मन्मुखोदितं गुरुमभ्यर्च्य विधिवत् कवचं यः पठेद्यतः 3 सकृद्वा यथा न्यासं सोऽपि पुण्ययुतो नरः देशिकः सर्वमन्त्रेषु ह्यधिकारी जपादिषु देवमभ्यर्च्य विधिवत् पुरश्चर्यां समाचरेत् अष्टोत्तरशतं जप्त्वा दशांशं हवनादिकां ततस्तु सिद्धकवचः पूर्णतामदनोपमः मन्त्रसिद्धिर्भवेत् तस्य पुरश्चर्या विधानतः गद्यपद्यमयी वाणी तस्य वक्त्रात् प्रजापते वक्त्रे तस्य वसेद्वाणी कमला निश्चला गृहे पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सकृत् अपि वर्षसहस्रायाः पूजायाः फलमाप्नुयात् विलिख्य भूर्जपत्रे तु स्वर्णस्थधारयेद्यदि कण्ठे वा दक्षिणे बाहौ सकुर्याद्दासवज्जगत् त्रैलोक्यं क्षोभवत्येव त्रैलोक्यविजयी भवेत् तद्गात्रं प्राप्य शस्त्राणि ब्रह्मास्त्रादीनि याति च मान्यानि कुसुमानीव सुखदानि भवन्ति हि स्पर्धान्निर्धूय भवने लक्ष्मीर्वाणी मुखे वसेत्
इदं कवचमज्ञात्वा यो जपेत् गणनायकं न स सिद्धिमवाप्नोति मूढो वर्षशतैरपि सर्वशत्रुक्षयकरं सर्वविघ्ननिवारणं सर्वापत्येकशमनं सर्वमोक्षस्य हेतुकं श्रीगणपति देवार्पणमस्तु। ब्रह्मबीजं शिरः पातु केवलं मुक्तिदायकं श्रीं बीजमक्षिणी पातु सर्वसिद्धिसमर्पकं हृल्लेखाश्रोत्रयोः पातु सर्वशत्रुविनाशिनी कामबीजं कपोलौ च सर्वदुष्टनिवारणं ग्लौं गं च गणपतये वाचं पातु विनायकः वरबीजं तथा जिह्वां वरदं हस्तयोस्तथा सर्वजनं मे च बाहु द्वयं कण्ठं गणेश्वरः वशं मे पातु हृदयं पातु सिद्धीश्वरस्तथा नाभिमानय मे पातु सर्वसिद्धिविनायकः जङ्घयोर्गुल्फयोः स्वाहा सर्वाङ्गं विघ्ननायकः गणपतिस्त्वग्रतः पातु गणेशः पृष्ठतस्तथा दक्षिणे सिद्धिदः पातु वामे विश्वार्तिहारकः दुर्जयो रक्षतु प्राच्याम् आग्नेयां गणपतस्तथा दक्षिणस्यां गिरिजजौ नैररित्यां शम्भुनन्दनः प्रतीच्यां स्थाणुजः पातु वायव्याम् आखुवाहनः कौबीर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः अधो गणपतिः पातु ऊर्ध्वं पातु विनायकः एताभ्यो 10 दिग्भ्यस्तु पातु नित्यं गणेश्वरः इदं कवचमाहात्म्यं न देयं यस्य कस्यचित् यस्य स्मरणमात्रेण मृत्योर्मृत्यु भवेत् स्वयम् इतीदं कथितं देवी ब्रह्मविद्याकलेवरं त्रैलोक्यमोहनं नाम कवचं ब्रह्मरूपकं सप्तकोटिमहामन्त्रास्तत्रादौ कथिताः प्रिये महागणपतेर्दिव्यं कवचं मन्मुखोदितं गुरुमभ्यर्च्य विधिवत् कवचं यः पठेद्यतः त्रिः सकृद्वा यथा न्यासं सोऽपि पुण्ययुतो नरः देशिकः सर्वमन्त्रेषु ह्यधिकारी जपादिषु देवमभ्यर्च्य विधिवत् पुरश्चर्यां समाचरेत् अष्टोत्तरशतं जप्त्वा दशांशं हवनादिकां ततस्तु सिद्धकवचः पूर्णतामदनोपमः मन्त्रसिद्धिर्भवेत् तस्य पुरश्चर्याविधानतः गद्यपद्यमयी वाणी तस्य वक्त्रात् प्रजापते वक्त्रे तस्य वसेद्वाणी कमला निश्चला गृहे पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सकृत् अपि वर्षसहस्रायाः पूजायाः फलमाप्नुयात् विलिख्य भूर्जपत्रे तु स्वर्णस्थधारयेद्यदि कण्ठे वा दक्षिणे बाहौ सकुर्याद्दासवज्जगत् त्रैलोक्यं क्षोभवत्येव त्रैलोक्यविजयी भवेत्
तद्गात्रं प्राप्य शस्त्राणि ब्रह्मास्त्रादीनि याति च मान्यानि कुसुमानीव सुखदानि भवन्ति हि स्पर्धान्निर्धूय भवने लक्ष्मीर्वाणी मुखे वसेत् इदं कवचमज्ञात्वा यो जपेत् गणनायकं न स सिद्धिमवाप्नोति मूढो वर्षशतैरपि सर्वशत्रुक्षयकरं सर्वविघ्ननिवारणं सर्वापत्येकशमनं सर्वमोक्षस्य हेतुकं श्रीगणपति देवार्पणमस्तु। ब्रह्मबीजं शिरः पातु केवलं मुक्तिदायकं श्रीं बीजमक्षिणी पातु सर्वसिद्धिसमर्पकं हृल्लेखाश्रोत्रयोः पातु सर्वशत्रुविनाशिनी कामबीजं कपोलौ च सर्वदुष्टनिवारणं ग्लौं गं च गणपतये वाचं पातु विनायकः वरबीजं तथा जिह्वां वरदं हस्तयोस्तथा सर्वजनं मे च बाहु द्वयं कण्ठं गणेश्वरः वशं मे पातु हृदयं पातु सिद्धीश्वरस्तथा नाभिमानय मे पातु सर्वसिद्धिविनायकः जङ्घयोर्गुल्फयोः स्वाहा सर्वाङ्गं विघ्ननायकः गणपतिस्त्वग्रतः पातु गणेशः पृष्ठतस्तथा दक्षिणे सिद्धिदः पातु वामे विश्वार्तिहारकः दुर्जयो रक्षतु प्राच्याम् आग्नेयां गणपतस्तथा दक्षिणस्यां गिरिजजौ नैररित्यां शम्भुनन्दनः प्रतीच्यां स्थाणुजः पातु वायव्याम् आखुवाहनः कौबीर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः अधो गणपतिः पातु ऊर्ध्वं पातु विनायकः एताभ्यो 10 दिग्भ्यस्तु पातु नित्यं गणेश्वरः इदं कवचमाहात्म्यं न देयं यस्य कस्यचित् यस्य स्मरणमात्रेण मृत्योर्मृत्यु भवेत् स्वयम् इतीदं कथितं देवी ब्रह्मविद्याकलेवरं त्रैलोक्यमोहनं नाम कवचं ब्रह्मरूपकं सप्तकोटिमहामन्त्रास्तत्रादौ कथिताः प्रिये महागणपतेर्दिव्यं कवचं मन्मुखोदितं गुरुमभ्यर्च्य विधिवत् कवचं यः पठेद् यतः 3 सकृद्वा यथा न्यासं सोऽपि पुण्ययुतो नरः देशिकः सर्वमन्त्रेषु ह्यधिकारी जपादिषु देवमभ्यर्च्य विधिवत् पुरश्चर्यां समाचरेत् अष्टोत्तरशतं जप्त्वा दशांशं हवनादिकं ततस्तु सिद्धकवचः पूर्णतामदनोपमः मन्त्रसिद्धिर्भवेत् तस्य पुरश्चर्याविधानतः गद्यपद्यमयी वाणी तस्य वक्त्रात् प्रजापते वक्त्रे तस्य वसेद्वाणी कमला निश्चला गृहे पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सकृत् अपि वर्षसहस्रायाः पूजायाः फलमाप्नुयात्
विलिख्य भूर्जपत्रे तु स्वर्णस्थधारयेद्यदि कण्ठे वा दक्षिणे बाहौ सकुर्याद्दासवज्जगत् त्रैलोक्यं क्षोभवत्येव त्रैलोक्यविजयी भवेत् तद्गात्रं प्राप्य शस्त्राणि ब्रह्मास्त्रादीनि याति च मान्यानि कुसुमानीव सुखदानि भवन्ति हि स्पर्धान्निर्धूय भवने लक्ष्मीर्वाणी मुखे वसेत् इदं कवचमज्ञात्वा यो जपेत् गणनायकं न स सिद्धिमवाप्नोति मूढो वर्षशतैरपि सर्वशत्रुक्षयकरं सर्वविघ्ननिवारणं सर्वापत्येकशमनं सर्वमोक्षस्य हेतुकं श्रीगणपतिदेवार्पणमस्तु।